ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। अथ द्वादशोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। एवं सततयुक्ता ये। एवं सततयुक्ता ये। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्तम्। ये चाप्यक्षरमव्यक्तम्। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः। अर्जुन उवाच। एवं सततयुक्ता ये। भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्तम्। तेषां के योगवित्तमाः। श्रीभगवान् उवाच। श्रीभगवान् उवाच। मय्यावेश्य मनो ये माम्। मय्यावेश्य मनो ये माम्। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। श्रद्धया परयोपेताः। श्रद्धया परयोपेताः। ते मे युक्ततमा मताः। ते मे युक्ततमा मताः। श्रीभगवान् उवाच। मय्यावेशमनो ये माम्। नित्ययुक्ता उपासते। श्रद्धया परयोपेताः। ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देशम्। ये त्वक्षरमनिर्देशम्। अव्यक्तं पर्युपासते। अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यं च। सर्वत्र गमचिन्त्यं च। कूटस्थं अचलं ध्रुवम्। कूटस्थं अचलं ध्रुवम्। ये त्वक्षरमनिर्देश्यम्। अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यं च। कूटस्थं अचलं ध्रुवम्। सन्नियम्येन्द्रियग्रामम्। सन्नियम्येन्द्रियग्रामम्। सर्वत्र समबुद्धयः। सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव। ते प्राप्नुवन्ति मामेव। सर्वभूतहिते रताः। सर्वभूतहिते रताः। सन्नियम्येन्द्रियग्रामम्। सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव। सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम्। क्लेशोऽधिकतरस्तेषाम्। अव्यक्तासक्तचेतसाम्। अव्यक्तासक्तचेतसाम्। अव्यक्ता हि गतिर्दुःखम्। अव्यक्ता हि गतिर्दुःखम्। देहवद्भिरवाप्यते। देहवद्भिरवाप्यते। क्लेशोऽधिकतरस्तेषाम्। अव्यक्तासक्तचेतसाम्। अव्यक्ता हि गतिर्दुःखम्। देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि। ये तु सर्वाणि कर्माणि। मयि सन्न्यस्य मत्पराः। मयि सन्न्यस्य मत्पराः। अनन्येनैव योगेन। अनन्येनैव योगेन। मां ध्यायन्त उपासते। मां ध्यायन्त उपासते। ये तु सर्वाणि कर्माणि। मयि सन्न्यस्य मत्पराः। अनन्येनैव योगेन। मां ध्यायन्त उपासते। तेषाम् अहं समुद्धर्ता। तेषाम् अहं समुद्धर्ता। मृत्युसंसारसागरात्। मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ।
भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्यावेशितचेतसाम् तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदत्स्व मय्येव मन आदत्स्व मयि बुद्धिं निवेशय मयि बुद्धिं निवेशय निवसिष्यसि मय्येव निवसिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः अत ऊर्ध्वन्न संशयः मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अत चित्तं समाधातुं अत चित्तं समाधातुं न शक्नोषि मयि स्थिरं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः अभ्यासयोगेन ततः मामि चाप्तुं धनञ्जय मामि चाप्तुं धनञ्जय अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामि चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मत्कर्म परमो भव मदर्थमपि कर्माणि मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि कुर्वन् सिद्धिमवाप्स्यसि अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतडप्यशक्तोऽसि अथैतडप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् ततः कुरु यतात्मवान् अतैतडप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ध्यानाकर्मफलत्यागः ध्यानाकर्मफलत्यागः त्यागाक्षान्तिरनन्तरं त्यागाक्षान्तिरनन्तरम् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानाकर्मफलत्यागः त्यागाक्षान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च मैत्रः करुण एव च निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः समदुःखसुखः क्षमी समदुःखसुखः क्षमी अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः
यो मद्भक्तः स मे प्रियः सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते क्षयः लोकान्नो द्विजते क्षयः हर्षामर्षभयोद्वेगैः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः मुक्तो यः स च मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते क्षयः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः उदासीनो गतव्यतः सर्वारंभ परित्यागी सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न त्वेष्टि यो न हृष्यति न त्वेष्टि न शोचति न कांक्षति न शोचति न कांक्षति शुभाशुभ परित्यागी शुभाशुभ परित्यागी भक्तिमान्य स मे प्रियः भक्तिमान्य स मे प्रियः यो न हृष्यति न त्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्य स मे प्रियः समशत्रौ च मित्रे च समशत्रौ च मित्रे च तथा मानापमानयोः तथा मानापमानयोः शीतोष्णसुखदुःखेषु शीतोष्णसुखदुःखेषु समसंगविवर्जितः समसंगविवर्जितः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसंगविवर्जितः तुल्यनिन्दास्तुतिर्मौनी तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते यतोक्तं पर्युपासते श्रद्धधाना मत्परमाः श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रियाः. In the Srimad Bhagavad Gita, in the 18th chapter, Lord Krishna says this, 18/71. Shraddhavananasuyascha Shrinuyadapi yo narah sopi muktas shubhal lokan
prapnuyat punya karmanam. Let's say the meaning. The person who has trust in this Shastra and who does not find fault with the Shastra, even if he merely listens to this teaching, let me repeat again, even if he merely listens to this teaching, he also on death would gain the auspicious worlds of those who do good karmas. Which means just listening to the Srimad Bhagavad Gita is a good karma. So please subscribe to my YouTube channel, Gita Reciting at Your Convenience. And more importantly, please like and share this video, because you could be instrumental in helping somebody add a good karma in their account somewhere around the world. Hare Krishna.